ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थस्य पादस्य द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे सर्वादौ वयं यत् सूत्रं पठितवन्तः तद् ऋजेश्च इति। ऋजधातोः ईकनिति प्रत्ययः भवति, स च कित् भवति इति सूत्रस्य अर्थः दृष्टः। तत्र ऋजीक उपहतः नाम उपहतार्थे ऋजीक इति शब्दः अत्र साधितः। ततः सर्तेर्नुं च इति अग्रिमं सूत्रं पठितं। सृधातोः ईकन् इति प्रत्ययः भवति, सः च कित् भवति। तत्र सृणीका लाला, लालार्थे सृणीका इति रूपं साधितं। ततः मृड कीककङ्कणौ, मृडः कीककङ्कणौ इति सूत्रं पठितं। मृडधातोः कीक अपि च कङ्कण इत्येतौ द्वौ प्रत्ययौ भवतः। ततः अलीकादयश्च इति सूत्रं पठितम्। अलीकादिगणे तत्र पठिताः शब्दाः केचन वर्तन्ते, ते किकन् प्रत्ययान्तः निपात्यन्ते, कीकन् प्रत्ययान्तः निपात्यन्ते। तत्र कीकन्नन्ताः निपात्यन्ते इति मूले एव उक्तम्। अतः अलीकं मिथ्या, व्यलीकं विप्रियं खेदो वा, वलीकं पडलप्रान्ते इत्यादीनि उदाहरणानि तत्र साधितानि। ततः कृतृभ्यामीषन् इति अग्रिमं सूत्रं पठितं। कृतृ आभ्यां धातुभ्याम् ईषन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र करीषः तरीषः इति उदाहरणद्वयं साधितं। ततः श्रुपृभ्यां किच्च इति अग्रिमं सूत्रं पठितं। श्रुपृ इति आभ्यां धातुभ्याम् ईषन् इति प्रत्ययः भवति, स च कित् भवति। तत्र शिरीषः पुरीषम् इति उदाहरणद्वयं साधितं। ततः अर्जेर्ऋजच इति अग्रिमं सूत्रं पठितं। तत्र अर्जधातोः ईषन् इति प्रत्ययः भवति, धातोः तत्र ऋज इति आदेशश्च भवति। ऋजीषं पिष्टपचनं, पिष्टपचनस्य नामान्तरं ऋजीषम् इति भवति इति पठितं। ततः अम्बरीषः इति अग्रिमं सूत्रमस्माभिः पठितम्। एतेन अयं शब्दः निपात्यते। अभिशब्दे अस्मात् धातोः अस्य निपातनं क्रियते। तत्र अम्बरीषः पुमान् भ्राष्ट्रम्, अमरस्तु क्लीबे अम्बरीषं भ्राष्ट्रो न इति उक्तवान्। ततः कृ शृ पृ कटिपटिशौटिभ्य ईरन् इति अग्रिमं सूत्रं पठितं। कृ इत्यादिभ्यः धातुभ्यः तत्र ईरन् इति प्रत्ययः भवति। करीरः शरीरं परीरं कटीरः पटीरः शौटीरः शौटीर्यं ब्राह्मणादि श्यया शौटीर्यम् इत्यपि सिद्धं भवति इति तत्र इमानि रूपाणि दृष्टानि। ततः वशेः कित् इति सूत्रं पठितं। वश धातोः ईरन् इति प्रत्ययः भवति, स च कित् भवति। उशीरम् इति सूत्रं पठितं। ततः कषेर्मुट्च, क्षन्तव्य उशीरम् इति उदाहरणं पठितं गतसूत्रस्य। ततः कषेर्मुट्च इति तत्र सूत्रं पठितं। कषधातोः ईरन् इति प्रत्ययः, तस्य मुडागमश्च भवति। कश्मीरो देशः, कश्मीर इति रूपमत्र साधितं।
ततः क्रियः उच्चा इति अग्रिमं सूत्रं पठितं। कृ धातोः तत्र ईरन् इति प्रत्ययः भवति। धातोः उदादेशः रपरस्सञ्च भवति। कुरीरं मैथुनम् इति अर्थे उदाहरणं साधितं। ततः घसेः किच्च इति सूत्रं पठितं। घसधातोः ईरन् इति प्रत्ययः भवति, स च कित् भवति। अतः क्षीरम् इति रूपं तत्र अस्माभिः साधितं। ततः गभीरगम्भीरौ इत्यनेन सूत्रेण अनयोः शब्दयोः निपातनं कृतं। तत्र गबेर्भः पक्षे च नुम् निपात्यते, अतः इदं शब्दद्वयं लभ्यते। ततः विषाविहा इति सूत्रं पठितं। तत्र स्यतेर्जहातेश्च विपूर्वात् आभ्याम् आप्रत्ययः नाम निपात्यते। विषा बुद्धिः, विहा स्वर्गः इति अर्थे एते द्वे अव्यये भवतः। ततः पच एलिमच् इति अग्रिमं सूत्रं पठितं। पच धातोः एलिमच् इति प्रत्ययः भवति, तस्य अर्थः दृष्टः। पचेदिमः वह्निः, पचेदिमः वह्निः अथवा रविः इति तत्र अर्थः दृष्टः। ततः शीङो धुक् लक् वलञ् वालनः इति सूत्रं पठितं। शी इति धातोः धुक् लक् वलञ् वालन् एते चत्वारः प्रत्ययाः भवन्ति। शीधु, शीलं, शैवलः, शैवालं, बाहुलकातवस्य पोपि, शैवालं, शैवलो न स्त्री, शेपालो, जलनीधिका इति इमानि उदाहरणानि क्रमशः अत्र दृष्टानि। ततः मृकणिभ्यां मूकोकणौ, मृकणिभ्याम् ऊकोकणौ इति सूत्रं पठितं। मृ अपि च कणाभ्यां धातुभ्याम् ऊक अपि च ऊकण इति एतौ द्वौ प्रत्ययौ यथासङ्ख्यं भवतः। तत्र मरूको मृगः, काणूकः काकः इति उदाहरणद्वयं तत्र साधितं। ततः वलेरूकः इति अग्रिमं सूत्रं पठितं। वलधातोः ऊक इति प्रत्ययो भवति इति सूत्रस्य अर्थः दृष्टः। ततः उलूकादयश्च इति अग्रिमं सूत्रं पठितम्। उलूकादिगणे पठिताः शब्दाः निपात्यन्ते। वलेः सम्प्रसारणम् ऊकश्च। उलूकौ इन्द्रपेचकौ, वावदूकः, भल्लूकः, शम्बूकः इति, नाम तत्र शमेर्बुक् इति गणसूत्रम् एकं पठितं सम्यक्। अतः एतानि उदाहरणानि तत्र साधितानि। ततः अग्रिमं सूत्रं पठितं। शलिमण्डिभ्याम् ऊकण इति। शलमण्ड आभ्यां धातुभ्याम् ऊकण इति प्रत्ययः भवति। शालूकं कन्दविशेषः, मण्डूक इति च अपरं रूपमत्र साधितं। ततः नियो मिहि इति सूत्रं पठितं। नी धातोः मि इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। नेमिहि इति उदाहरणं साधितं। ततः अर्तेरूच्च इति सूत्रं पठितं। तत्र ऋ धातोः ऊत् इति नाम मि प्रत्ययः भवति, अपि च धातोः ऊदादेशः भवति, ऊर्मिः। तत्र तपरकरणं कृतं भवति। तथा भुवः कित् इति अग्रिमं सूत्रं पठितं। भूधातोः मि प्रत्ययः भवति, स च कित् भवति। भूमिः इति रूपं साध्यते, कित्वसामर्थ्यात् गुणः न भवति। ततः अश्नोते रशच इति अग्रिमं सूत्रं पठितं। अश धातोः मि प्रत्ययः भवति। धातोः तत्र रश इति च आदेशः भवति, रश्मिः इति रूपं साधितं। ततः दल्मिः इत्यनेन सूत्रेण दल्मिति शब्दः निपातितः। दलधातोः मि प्रत्ययान्तः। दल्मिः इन्द्रायुधम् इति इन्द्रायुधार्थे अयं शब्दः अस्माभिः अत्र पठितः। एतावन्ति सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। भुवः कित् भूसत्तायामित्यस्मात् मि प्रत्ययः सकिदित्यर्थः। भूमिरिति कित्वान्नगुणः। अत्र अर्तिभुवोरुचेत्येव सूत्रं कर्तुं शक्यं। भुवः किदिति त्यक्तुं शक्यं, न च भूमिरित्यत्र गुणप्रसङ्गः। ऊकारस्य उकारविधानसामर्थ्यात्
सामर्थ्येन गुणाभावस्य सिद्धत्वात्। अश्नोतेरश्च अशुव्याप्तौ अस्मात् मिः धातोः रसादेशश्च रश्मीरिति किरणप्रग्रहौ रश्मौ इत्यमरः दल्मिः इत्थन्निपात्यते इत्यर्थः धातुं प्रदर्शयति दलविसरणे इति एतावत्पर्यन्तः च व्याख्याभागः गते पाठे अस्माभिः पठितः। अयम् अस्माकं क्रमे तत्र उणादिप्रकरणस्य चतुर्थपादस्य द्वितीयः पाठः सम्पन्नः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्य चतुर्थस्य अस्य पादस्य तृतीयः पाठः तत्र आरब्धः भवति। तत्र अग्रे सूत्रं भवति वीजाज्वरिभ्योनिः इति। तत्र वीजाज्वरिभ्यः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः बहुवचनान्तं निः इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति वी गतिव्याप्त्यादौ ज्यावयोहानौ ज्वररोगे एभ्यः निप्रत्ययः। सम्यक्। तत्र व्याख्याता कथयति ननु वेणिरित्यत्र कथं णत्वं रसाभ्यां परत्वाभावात् इत्यत्र आह बाहुलकादिति मूले बाहुलकाण्णत्वं वेणिः स्यात् केशविन्यासः प्रवणी च स्त्रियाम् उभे इत्युच्यते। व्याख्याता कथयति अमरकोशमाह वेणिः स्यात् केशविन्यास इति। एवं खलु। ज्याधातोः नि ज्यानिः मूले अस्ति खलु। अर्थस्तु नोक्तः। वृद्धावस्था इति भवति ज्यानिः। ज्वरधातोः जूर्णिः तत्र व्याख्याता कथयति जूर्णिरिति ज्वरधातोः ज्वरत्वरेत्यूट् खलु। पूर्वं सूत्रमिदमस्माभिः पठितं वर्तते। ज्वरत्वरस्त्रीव्यविवामपदहायाश्च एवं खलु। अतः ऊठि सति जूर्णि पूर्वपादिकं कृत्वा न ज्वरित्यत्र एवम् अकारवकारयोः ऊठ् जूर्णि णत्वं रसाभ्याम् इत्यादिना जूर्णि विभक्तिकार्ये कृते जूर्णिः इति सिद्ध्यति। कोऽर्थः स्त्रीरोगविशेषः। अस्तु। तत्त्वबोधिन्यां कथयति जूर्णिः स्त्रीरोगः। जानि इत्यत्रापि कथयति जानिर्हानौ स्रवन्त्याञ्च। अस्तु। अग्रे सूत्रं भवति सृवृषिभ्यां कित्। सृवृषिभ्यामिति पञ्चम्यन्तं कित् इति प्रथमान्तं। तत्र सृच वृषिश्च सृवृषि ताभ्यां सृवृषिभ्यां गतसूत्रात् नाम वीजा इत्यादि सूत्रात् निः इति अनुवर्तते। सूत्रार्थं कथयति व्याख्याता सृगतौ वृषुसेचने आभ्यां निः कित् स्यात्। एवं खलु। सृणि कित्वात् गुणः न भवति। णत्वम् अटकुवाङ्मम् इत्यनेन नैव ऋवर्णान् न सृणत्वं वाच्यं। तदेव कथयति व्याख्याता ऋकारात् परत्वान् णत्वं कित्वान् न गुणः। सृणिरङ्कुशः व्याख्याता अपि कथयति अङ्कुशो स्त्रीसृणिः इत्यमरः स्त्रियाम् इत्यमरः। अग्रे वृषधातोः नि वृष्णिः क्षत्रियमेषयोः इत्युक्तं। व्याख्याता कथयति रसाभ्यामिति णत्वं नेः कित्वात्
गुणस्तु न भवति, लघुपदगुणस्तु न भवति। अतः वृष्णिः इति सिद्ध्यति। ततः अङ्गेर्नलोपश्च इति अस्ति अग्रिमं सूत्रम्। तत्र अङ्गेः इति पञ्चम्यन्तं भवति, नलोपः इति प्रथमान्तं भवति। एवं खलु। वीजा इत्यादिसूत्रात् निः इत्यनुवर्तते। सूत्रार्थः उच्यते व्याख्यात्र अगिर्गत्यर्थः अस्मान्निः स्यात् धातोः इदित्वा लब्धस्य नकारस्य लोपश्च इत्यर्थः। एवं खलु। अतः अग्निः नाम अङ्ग्नि, अनग्नि नकारस्य लोपः अग्नि, अग्नि विभक्तिकार्ये अग्निः इति सिद्ध्यति। तत्र व्याख्याता कथयति किदित्यनुवर्त्य नेः कित्वविधाने अपि धातोः इदित्वात् अनिदिताम् इति लोपः न स्यादिति नकारलोपविधानं कृतं। नकारलोपविधानस्य इदमत्र प्रयोजनं भवति इति। तर्हि अनिदिताम् इति व्यवस्था पाणिनेः प्राक्तनव्याकरणेषु अपि आसीत् इति स्मर्यते, इति यत्र अनुभूयते। अतः शाकटायनः तु पाणिनेः प्राक्तनः। यदि शाकटायनेन उणादिसूत्राणि लिखितानि तर्हि अनिदिताम् इति व्यवस्था अथवा एतादृशी व्यवस्था पूर्वमपि आसीत् इति ज्ञायते खलु। अतः सूत्रान्तरेण स्यात्, नाम सूत्रस्वरूपं कदाचित् भिन्नं स्यात्, परन्तु व्यवस्था तु आसीत् इति भाति। सम्यक् भवतु। अग्रे सूत्रं भवति। आम्, व्याख्याता इङ्गितं करोति वहि श्री श्रुयु। मूले सूत्रं पश्यामश्चेत् वहि श्री श्रुयु दृग्लाः त्वरिभ्यो नित् इति प्रकृते अग्रिमम् अत्र सूत्रं भवति। तत्र सूत्रस्य प्रथमं पदं वहि श्रीषु इत्यादि पञ्चम्यन्तं भवति, नित् इति प्रथमान्तं भवति। वीजेति सूत्रात् निः इत्यनुवर्तते, वीजेत्यादिसूत्रात्। सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता कथयति वः प्रापणे श्रियसेवायां श्रुश्रवणे युमिश्रणे द्रुगतौ ग्लैहर्षक्षये ओहाक्त्यागे ञित्वरसम्भ्रमे एभ्यः निप्रत्ययः स्यात् सः च नित् नित्वं स्वरार्थम्। एवं खलु। निदाश्रितस्वरः अपेक्षितः, तदर्थं प्रकृते नित्वं कृतम् इति भावः। एवं खलु। तर्हि क्रमशः रूपाणि साधयामः। सूत्रे प्रथमः भवति धातुः वः इति। वः प्रापणे। एवं खलु। तस्मात् निप्रत्ययः कृतश्चेत् वह्नि वह्नि अग्न्यर्थे अयं शब्दः भवति। श्री धातु नैव श्रु धातोः तत् नैव श्रियसेवायाम् इति अस्ति खलु आदौ। श्री धातोः निप्रत्यये णत्वे श्रेणी धातोः गुणः च सार्वधातुकार्धधातुकयोः इत्यनेन श्रेणिः इति सिद्ध्यति। सम्यक्। श्रु धातोः निप्रत्यये श्रोणि विभक्तिकार्ये कृते श्रोणिः इति सिद्ध्यति। युमिश्रणां विश्रणयोः इत्यस्मात् योनिः इति सिद्ध्यति। युनि योनिः। ततः द्रु धातोः द्रोणिः सर्वत्र सार्वधातुकार्धधातु इत्यनेन गुणः सति निमित्ते णत्वञ्च। ग्ला धातोः ग्लानिः। ततः हा धातोः हानिः। पश्यन्तु, हानि इति शब्दः अनेनापि सूत्रेण सिद्ध्यति। ततः
तत्र तूर्णिः हानिः इत्यत्र कः धातुः स्वीकृतः? ओहाक्त्यागे एवमेव तूर्णिः तत्र तृ धातुः खलु नैव तृधातुना त्वरा ङित्वरा सम्भ्रमे त्वर इति धातुः भवति तदेव व्याख्याता कथयति त्वरधातोः प्रत्यये ज्वरत्वरेत्यूठ् एवं खलु तेन ऊठ् भवति रसाभ्यामिति णत्वम् अतः तूर्णिः इति सिद्ध्यति तूर्णीत्येतस्य अर्थस्तु नोच्यते वस्तुतः मानम् इति अपि अर्थः भवति द्रष्टव्यं कोशः इतोपि द्रष्टव्यं तत्तोधिन्याम् अपि द्रष्टुं शक्यते यदि स्यात् क्वचित् भवतु ततः मूले उच्यते बाहुलकान् म्लानिः एवं खलु म्लैः हर्षक्षये एतस्मात् आदे च उपदेशे सति निप्रत्यये म्लानिः इति सिद्ध्यति सम्यक् इति अत्र विशेषः भवति अग्रिमं सूत्रं प्रति इङ्गितं करोति व्याख्याता घृणि पृश्नि मूलं पश्यामश्चेत् घृणि पृश्नि पार्ष्णि चूर्णि भूर्णि इत्यस्ति सूत्रम् मूले उक्तम् एते पञ्च निपात्यन्ते व्याख्याता अपि कथयति एते निपात्यन्ते प्रथमः शब्दः घृणिः कोऽर्थः मूले दृश्यते किरणः व्याख्याता कथयति घृक्षरणदीप्त्योः इत्यस्मात् निप्रत्यये णत्वम् एवं खलु गुणाभावे गुणाभावः निपातनात् नाम गुणः न भवति इति तत् निपातनादेव अत्र उच्यते इति ततः पृश्नि इति द्वितीयः शब्दः वर्तते कथयति स्पृशसंस्पर्शने इत्यस्मात् प्रत्यये सकारलोपः गुणाभावश्च निपात्यते मूले उक्तं खलु स्पृशतेः सलोपः धातौ आद्यः यः सकारः तस्य लोपः इति भावः पृश्निः कोऽर्थः अल्पशरीरः अल्पम् एव यस्य शरीरं बहु भारयुतम् अथवा दृढं नास्ति अल्पशरीरः एवं खलु पृषेर्वृद्धिश्च पार्षणि इति शब्दः अस्ति खलु अग्रिमः तत्र कथयति व्याख्याता मूले तु उक्तवान् पृषेर्वृद्धिश्च पार्षणिः पादतलम् अग्रे उच्यते चेत् पृष्णि सेचने अस्मान् निप्रत्यये धातुर्वृद्धिर्निपात्यते इति अस्मिन् शब्दे इदमिदं निपात्यते सम्यक् तदेव कथयति अग्रे पृषुसेचने अस्मान् निप्रत्यये धातुर्वृद्धिर्निपात अस्तु ऋकारस्य आरवृद्धिः रसाभ्यामिति णत्वं भवतु चूर्णीति अग्रिमः शब्दः वर्तते चरगतौ इत्यस्मात् निप्रत्यये रसाभ्यामिति णत्वम् उपधायाः ऊत्वं च निपात्यते चूर्णिः इति तस्यापि बहवः अर्थाः कोशे द्रष्टुं शक्यन्ते मूले तावत् चूर्णिः कबर्दकशतम् इति कथयति कबर्तकानां शतं पण्यव्यवहारद्रव्यविशेषः विस्तरेण कोशाः इतोपि अर्थान्तराय द्रष्टव्याः अन्तिमशब्दः भूर्णिः तत्र मूले कथयति खलु बिभर्तेरुत्वं धर्मणि किम् अस्ति धरणि भूर्णिर्धरणि
रेफः अस्ति सः तत्र यः मम पुस्तके स्फुटः न दृश्यमानः वर्तते इति। अस्तु, तदा तत्र उच्यते अग्रे डुभ्रियधारणपोषणयोः अस्मान् निप्रत्यये धातोः अन्त्यस्य ऊत्वं निपात्यते रपरत्वं रसाभ्याम् इति णत्वम्। एवं खलु। भूर्णिः इति तत्र सिद्धं भवति। एवं किल इति अयम् अस्ति अत्र कश्चन विशेषः। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं दृश्यते वृद्भ्यां विन् इत्यस्ति। वृ अपि च दृ आभ्यां धातुभ्यां विन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। व्रीयवर्णे दृङ् आदरे आभ्यां विन् इत्यर्थः इति कथयति व्याख्याता। वर्विः इति धातोर्गुणः नाम वृधातोः विन् ऋवर्णस्य अर् इति गुणः वर्वि वर्वि विभक्तिकार्ये कृते वर्विः वर्विर् घस्मरः इति कथयति। नाम यः बहु खादति, सम्यक् खादति, सः वर्विः, सः एव च घस्मर इत्युच्यते। दृधातोः विनि दर्वि खलु। पाककर्मणि अथवा परिवेशनादिकर्मणि प्रयुज्यमानपात्रविशेषः उपकरणविशेषो दर्विः इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामश्चेत् सूत्रं दृश्यते जृषृस्त्रुजागृभ्यः क्विन् इति। व्याख्याता तत्र कथयति जृवयोहानौ श्रुहिंसायां स्त्रुय आच्छादने जागृनिद्राक्षये एभ्यः क्विन् स्यात् कनावितौ। एवं खलु। तथा चेत् वि इत्येव अवशिष्यते। एवं खलु। ततः उदाहरणानि साध्यन्ते। जृधातोः जीर्विः परशुः इत्युच्यते। व्याख्याता कथयति कित्वात् गुणाभावे ऋत इद्धातोः इति इत्वे हलिच इति दीर्घे रूपम् इति भवति। एवं खलु। जीर्विति कथयति वेरपृक्तस्य इति लोपस्तु न अपृक्तस्य इत्युक्तेः अयं तु नापृक्तः। एवं खलु। यत्र पृक्तः गृह्यते विचः वा क्विपः वा तत्र इकारः इति संज्ञकः अथवा उच्चारणार्थकः भवति, अतः अपृक्तभूतः लभ्यते। एवं खलु। अत्र तु तथा नास्ति। व्याख्यानात् नाम इकारः प्रत्ययावयवभूत एव, प्रत्ययात् पृथक् नास्ति। सम्यक्। ततः श्रृ इति धातुः अस्ति, तत् शीर्विः प्रक्रिया जीर्विः इति पदं। शीर्विर्हिंस्रः श्रुहिंसायाम् इति धातुः खलु। ततः स्तृ इति धातुः खलु। स्तीर्विः प्रक्रिया सर्वापि जीर्विति वत्। को अर्थः अध्वर्युः। ततः जागृविः को अर्थः नृपः इति अर्थः। एवं खलु। क्विनः कित्वात् जागृति ऋवर्णस्य गुणः न भवति, अन्यथा जागृविति किमपि अनिष्टं भवति स्म। जागृविः नृपः इति इमानि उदाहरणानि अस्य सूत्रस्य भवन्ति। अग्रे सूत्रं भवति दिवो द्वे दीर्घश्चाभ्यासस्य। व्याख्याता दिवो द्वे इति इङ्गितं करोति। प्रकृते तदेव जृषुस्त्रुजागृभ्यः क्विन्नित्यतः क्विन्नित्यनुवर्तते। सूत्रार्थः व्याख्यात्र उच्यते दिवु क्रीडा विजिगीषादिषु अस्मात् क्विन् धातोर्द्वित्वम् अभ्यासस्य दीर्घश्च स्यादित्यर्थः। दीदिविरिति मूले पश्यन्तु। दीदिविः स्वर्गमोक्षयोः। तर्हि दिवधातोः अपि क्विन् भवति।
खलु धातोः द्वित्वम् अभ्यासस्य च दीर्घः दीदिवि विभक्तिकार्ये कृते दीदिविः इति सिद्ध्यति। व्याख्याता पुनर्ह्रस्व इति अभ्यासह्रस्वस्तु न शङ्क्यः लक्ष्ये लक्षणस्य इति न्यायात् नाम लक्ष्ये लक्षणस्य सकृदेव प्रवर्तनात् इति कथयति। न च अभ्यासदीर्घात् पूर्वम् इकारस्य ह्रस्वविधाने फलाभावात् इति ह्रस्वो न प्रवर्तते। एवञ्च लक्ष्ये लक्षणमिति न्यायविरोधः इति वाच्यं फलाभावेऽपि पर्जन्यवच्छास्त्रप्रवृत्त्या दीर्घात् पूर्वं ह्रस्वप्रवृत्तेर्दुर्वारत्वात् नाम ह्रस्वः भवत्येव ततः दीर्घः इति भावः। ओदनोस्त्री दीदिविः इत्यमरः इति केचन अन्येपि विशिष्टाः विचाराः अत्र उक्ताः अभूवन्। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। कृविघृष्विच्छवि मूले पश्यामश्चेत् कृविघृष्विच्छविस्थवि किकीदिवि इति दृश्यते। तत्र सूत्रे एकमेव पदं भवति, प्रथमा विभक्तेः च एकवचनमत्र भवति, समाहारः च भवति। व्याख्याता कथयति डुक्रियकरणे घृषु सेचने छोछेदने ष्ठागतिनिवृत्तौ दिवु क्रीडादौ किकिपूर्वः एवं खलु किकि दिवि अयं शब्दः पृथकेव वर्तते। किकि दिवि किकि पूर्वः कथयति एते क्विन्नन्ताः निपात्यन्ते इत्यर्थः। तत्र कृविरित्यत्र कित्वान्न गुणः। प्रथमः शब्दः अस्ति खलु किविः कृविः इति। एवं घृष्विरित्यत्रापि कृविस्तन्तुवायद्रव्यं तन्तुवायस्य द्रव्यविशेषः कृविः इत्युच्यते। वयनार्थम् उपयुज्यमानम् उपकरणादिकं किमपि। अग्रे घृष्वि घृष्विर्वराहः इत्यस्ति। वराहः इति अर्थः अस्य शब्दस्य भवति। अत्रापि क्विनः कित्वाद् गुणाभावः द्रष्टव्यः। ततः छविः मूले उक्तं खलु छास्थोर्ह्रस्वत्वञ्च कथयति छोछेदन इत्यस्मात् प्रत्यये आदेच इत्यात्वे ह्रस्वः अनेन निपात्यते तच्छविः इति सिद्ध्यति खलु। अर्थः दीप्तिः अथवा कान्तिः। एवं स्थविरित्यपि स्थविस्तन्तुवायः इति तन्तुवायस्य कृते इदम् उच्यते। अग्रे कथयति किकीदिविः कथयति दिवधातोः किकि पूर्वात् क्विनि कित्वात् लघुपदगुणाभावे लोपो विर्वलिति धातुवकारस्य लोपे किकि शब्दावयवस्य अन्त्यस्य इकारस्य दीर्घो निपात्यते। अथ चाशः किकीदिविः इत्यमरः मूले उक्तं खलु दीव्यतेः किकि पूर्वात् किकीदिविश्चाशः इति। तर्हि कोऽर्थः चाशः नाम एवं खलु कश्चन पक्षीविशेषः नीलकण्ठाख्यः पक्षीविशेषः। विनिमय इति मूले उक्तं खलु बाहुलकात् ह्रस्वदीर्घयोः विनिमयः चाशेण
किकिदीविना इति कोऽर्थः कथयति दिव्यशब्द इकारस्य दीर्घः किकिशब्दावयवस्य ह्रस्वः इत्यपि निपात्यते लोके उभयोरपि दर्शनात् इति भावः तदेव आह चाषेण किकिदीविनेति पूर्वं किकिदिविः इति साधितं खलु अत्र किकिदीवि इति साध्यते खलु पूर्वं किकिशब्दस्य दीर्घः आसीत् दिवि इत्यस्य ह्रस्वः दृश्यते स्म अधुना किकिशब्दस्य ह्रस्वः अस्ति दिविशब्दस्य दीर्घः अस्ति इति उभयथापि प्रयोगस्य दर्शनात् इत्थं व्याख्यानं बाहुलकात् तत्र क्रियते इति भावः सम्यक् अग्रे भवति सूत्रं पातेर्डतिः इति पातेः इति पञ्चम्यन्तं भवति डतिः इति प्रथमान्तं भवति तत्र पाधातोः ष्टिपानिर्देशः कृतः वर्तते रक्षणार्थकः व्याख्याता कथयति पारक्षणे अस्मात् डतिप्रत्ययः पतिरिति डित्वाट्टिलोपः एवं खलु डित्वसामर्थ्यात् अभस्यात् टेर्लोपः इति पा इत्यत्र विद्यमानः यः आकारः सः लुप्यते पु अति पति विभक्तिकार्ये पतिः इति सिद्ध्यति अग्रिमं भवति सूत्रं शकेर्रितिन् इति शकेः इति पञ्चम्यन्तं ऋतिन् इति प्रथमान्तं भवति शकधातोः ऋतिन् इति प्रत्ययो भवति इति सूत्रस्य अर्थः व्याख्याता तदेव कथयति शक्लु शक्तौ अस्मात् ऋतिन् इत्यर्थः शमलं शकृत् इत्यमरः शक् ऋतिन् ऋतिन् इत्येतस्य ऋत् इति अवशिष्यते शक् ऋत् शकृत् न वा नकारः स्वरार्थः इति संज्ञकः इकारस्यापि इकारस्तु उच्चारणार्थकः ऋत् इति अवशिष्यते धातुः कः शक् इति अस्तु एतावानेव विशेषः न विष्ठा अथवा पुरीशम् इति अर्थः भवति अग्रे सूत्रं भवति अमेरतिः इति अमेः इति पञ्चम्यन्तम् अतिः इति प्रथमान्तम् एवं खलु कथयति अमगत्यादौ अस्मात् अस्मात् इति जातमस्ति व्याख्यायां दोषः जातः अस्ति एकः अस्मा वारणीयः कथयति अमगत्यादौ अस्मात् अतिप्रत्ययः इत्यर्थः एवं खलु तर्हि अम् अति अमतिः कोऽर्थः कालः नमतिः अमतिः इति तु न गत्यर्थकः अम् इति धातुः मूले भवति तस्मात् अतिप्रत्ययः स्वीक्रियते इति भावः कालः इति अर्थो भवति गच्छति इति कृत्वा अमति अमगतौ गतौ अग्रे सूत्रं भवति वहि वस्यर्तिभ्यश्चित् इति वहि वस्यर्तिभ्यः इति पञ्चमी बहुवचनान्तं भवति चित् इति प्रथमान्तं भवति एवं खलु तत्र प्रकृतसूत्रे अमेरतिः इत्यतः अतिः इत्यनुवर्तते व्याख्याता कथयति वः प्रापणे वसनिवासे ऋगतौ एभ्यः अतिप्रत्ययः स्यात् स च चित् चित्करणं स्वरार्थम् एवं खलु वः अति वहतिः कोऽर्थः पवनः इति वस अति वसतिः कोऽर्थः गृहयाभिन्मन्योः गृहयामिन्योः क्षन्तव्यः गृहयामिन् व्याख्याता कथयति
वसतिरिति वसति रात्रिवेश्मनोः इत्यमरः। रात्र्यर्थे वेश्म अर्थात् गृहार्थे च भवति। ततः ऋ धातोः अति प्रत्यये धातोः गुणः भवति अरतिः क्रोधः इति। एवं खलु। अरतिररिः अरतिः क्रोधः भवति, अरतिः शत्रुः भवति इति। अथवा अरिरर्तिः अरिरर्तिः अरिः अरतिः अरिररतिः क्वचित् श्लोके पद्ये प्रासः उत्पादयितुं शक्यते आभ्यां शब्दाभ्याम्। अरतिः अरिः अस्तु। एवमेव उक्तं, सः विषयः अत्रत्यः न यद्यपि। अग्रे सूत्रं भवति अञ्चेः को वा इति। एवं खलु। अञ्चेः इति पञ्चम्यन्तं भवति, कः इति प्रथमान्तं, वा इति अव्ययपदं भवति। एवं खलु। अमेरतिः इत्यतः अतिः इत्यनुवर्तते। सूत्रार्थः व्याख्यात्रा उच्यते। तत्र कथयति अञ्चुगतौ अस्मात् अतिः स्यात् ककारश्चान्तादेशः विकल्पेन इति। एवं खलु। अञ्च अति ककारः अन्तस्य स्थाने अङ्क अति अङ्कति अङ्कतिरञ्चतिर्वातः वातः वातस्य नामद्वयम् अङ्कतिः अञ्चतिः। अग्रे सूत्रं भवति हन्तेरङ्ह च इति। सूत्रे हन्तेः इति पञ्चम्यन्तं भवति, अंह इति प्रथमान्तं भवति, लुप्तप्रथमान्तम्। अमेरतिः इत्यतः अतिः इत्यनुवर्तते। व्याख्यात्रा सूत्रार्थ उच्यते। मूलेपि उक्तं, मूले पश्यामः तु हन्तेः अतिः स्यात् अंहादेशश्च धातोः। व्याख्याता विस्तरेण कथयति हनहिंसागत्योः अस्मात् अतिप्रत्ययः धातोः अंहादेशश्च। तर्हि हन् अति अंह अति अंहति। एवं खलु। कथयति व्याख्याता अंहतिरित्यस्य अर्थं विवृण्ण अमरकोशोक्तिमाह प्रादेशनं निर्वपणमिति। मूले पश्यामः। हन्ति दुरितम् अनया अंहतिर्दानं, नाम दानमिति एकः अर्थः। अग्रे अस्ति प्रादेशनं निर्वपणम् अपवर्जनम् अंहतिः। एतेपि अन्ये अर्थाः अत्र भवन्ति। दानम् इति तु अस्ति। एवं खलु। इति एते विभिन्नाः अर्थाः अत्र भवन्ति। अग्रे सूत्रं वर्तते रमेर्नित् इति। रमेः इति पञ्चम्यन्तं भवति, नित् इति प्रथमान्तं भवति। तत्र अमेरतिः इत्यतः अतिः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति रमुक्रीडादौ अस्मात् अतिप्रत्ययः स च नित् स्यात्। एवं खलु। नित्वं स्वरार्थम् इति। एवं खलु। कोऽर्थः साध्यते? रमतिः कालकामयोः। कालः इत्यपि अर्थः भवति, कामः इत्यपि अर्थः भवति। रमतिः। अग्रे सूत्रं भवति सूडः क्रिः इति। क्षन्तव्यः सूङः क्रिः। एवं खलु। सूङः इति पञ्चम्यन्तं भवति, क्रिः इति प्रथमान्तं भवति। व्याख्याता कथयति शूङ् प्राणिप्रसवे अस्मात् क्रिः प्रत्ययः इत्यर्थः। क्रिः इत्येतस्य क्रि इति अवशिष्यते।
सूरिः सूरि कित्वात् गुणाभावः धीमान् सूरिः कृतिकृष्टिः इत्यमरः। धीमदादयः अर्थाः अस्य शब्दस्य भवन्ति इति भावः। ततः अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति अधिषदि। मूले पश्यामश्चेत् अधिषदि भूषुभिभ्यः कृन् इति। अत्र कृन् अस्ति, नित्करणमस्ति। व्याख्याता सूत्रार्थं कथयति अदभक्षणे शदृशातने भूसत्तायां शुभशोभार्थे एभ्यः कृन् इत्यर्थः। कृन् प्रत्ययः भवति। तत्र कनावितौ तर्हि किमवशिष्यते रि इत्येव। नित्वम् आद्युदात्तार्थं नाम आद्युदात्तस्वरार्थम्। अतः तत्र अदि एतस्मात् कृनि अद्रिः इति रूपं सिद्धं भवति। अद्रि इति शब्दस्य पर्वतः इति अर्थः खलु। एवं शदि इति धातोः कृनि शद्रिः कोऽर्थः शर्करा। ततः भूधातोः भूरि कोऽर्थः प्रचुरं पर्याप्तं मूले उक्तमेव अस्ति। शुभधातोः कृनि शुभ्रिः ब्रह्मा इति अर्थः उक्तः वर्तते। सम्यक्। अग्रिमं सूत्रं भवति वङ्क्र्यादयश्च इति। तत्र वङ्क्र्यादयः इति प्रथमान्तं पदं भवति, च इति अव्ययपदं भवति। वङ्क्रि आदिः येषान्ते वङ्क्र्यादयः। व्याख्याता तत्र सूत्रार्थं कथयति एते निपात्यन्ते प्रत्ययमाः कृन्नन्ताः। मूले उक्तं खलु कृन्नन्ताः निपात्यन्ते। वङ्क्रिरिति व्याख्याता वक्कि कौटिल्य अस्मात् कृन् धातोः इति त्वान्नुम् अनुस्वारपरसवर्णौ वङ्क्रिः। मूले कथयति वङ्क्रिर्वाद्यं भेदः गृहदारु पार्श्वास्थि च। वप्रि कथयति व्याख्याता वप्रिरिति डुवप् बीजसन्ताने इत्यस्मात् रूपं प्रत्ययसखित्वेपि निपातनात् सम्प्रदारणाभावः। सम्यक्। न वप्रिः कोऽर्थः क्षेत्रम्। एवं खलु। अग्रे कथयति अहिर्भाषार्थः नाम धातुः अघिवदिमघि गत्याक्षेपे इति पठितः अघिः ताभ्यां कृनि अह्रिः अङ्घ्रिरिति रूपे। मूले उक्तं खलु अङ्घ्रिः अङ्घ्रिरङ्घ्रिश्च चरणः। अङ्घ्रिः इत्युच्यते अङ्घ्रिः इत्यपि उच्यते। चरणस्य अभिप्रायः निपात्यते अत्र। तदिहि सौत्रः ततः पूर्वं व्याख्याता कथयति उभयत्रापि धातोः इदित्वान् नलोपो न अस्तु। अग्रे कथयति तदि सौत्रः धातुः न वा तन्द्रिर्मोहः इति तदधातोः कृनि इदित्वान्नुं तन्द्रिर्मोहः बाहुलकात् गुणः भेरिः इति अग्रे धातुः स्वीक्रियमाणः वर्तते। कः धातुः अत्र स्वीकर्तव्यः? भी धातु भी भये तस्मात् कृनि भेरि इति बाहुलकात् सति नाम कित्वम् अस्ति चेदपि कृनः गुणः निपात्यते भेरिः इति सिद्ध्यति। वाद्यविशेषः भवति इति वङ्क्र्यादयश्च इति सूत्रगतः विशेषः भवति। अग्रे सूत्रं भवति राशदिभ्यां त्रिपु इति सूत्रं पूर्वं श्रुतं वर्तते स्त्रीप्रत्ययप्रकरणे कृतिकारादक्तिनः इत्यादि पठनसमये। अस्तु
राषदिभ्यामिति पञ्चम्यन्तं त्रिप् इति प्रथमान्तं। तत्र रा अपि च षद् आभ्यां धातुभ्यां त्रिप् इति प्रत्ययो भवति। एवं खलु। रा तत्र तदेव दानार्थकः भवति। षदृशादने आभ्यां त्रिप् स्यात् इति व्याख्याता कथेन अस्ति। रा त्रिप् त्रिपः त्रि अवशिष्यते। रा पित्करणम् अनुदात्तौ सुप्पितौ इत्यादि विधानार्थम्। अस्तु, रात्रि रात्रि विभक्तिकारे रात्रिः इति भवति। षद् धातोः त्रिपि शत्रिः कोऽर्थः कुञ्जरः अर्थात् मेघः। दकारस्य खृचैत्यनेन चर्त्वात् तकारः लभ्यते, अतः शत्रिः इति रूपमत्र सिद्धं भवति। अग्रे सूत्रं भवति, तत्र मूले व्याख्यायाञ्च अदेस्त्रिनिश्च इत्यस्ति। अदेः इति पञ्चम्यन्तं भवति, त्रिनिः इति प्रथमान्तं, च इति च अव्ययं भवति। तत्र कथयति सूत्रार्थं व्याख्याता, अदभक्षणे अस्मात् त्रिनिः स्यात्, अस्मात् त्रिनिः चकारात् त्रिप् च स्याताम् इति। चा त्रिप् इति मूलेपि उक्तवान् खलु। तर्हि अत्रिणौ अत्रिणः नाम त्रीणि प्रत्ययपक्षे इदं त्रीण्याः अर्थात् त्रीणि प्रत्यये आह अत्रि सौच इत्यादिना दीर्घः भवति खलु। अत्रिणाविति नकारान्तत्वप्रदर्शनाय उक्तं, नाम द्विवचने बहुवचने च रूपमिति भावः। अत्रिः अत्री अत्रयः कथयति त्रिपि रूपम्, इकारान्तत्वप्रदर्शनाय च इमानि त्रीणि रूपाणि उक्तानि इति भावः। सम्यक्। अग्रे सूत्रं भवति पतेरत्रिन् इति। पतेः इति पञ्चम्यन्तम्, अत्रिन् इति प्रथमान्तं भवति। सम्यक्। तत्र सूत्रार्थः उच्यते पत्लुगतौ अस्मात् अत्रिन् प्रत्यय इत्यर्थः। एवं खलु। किम् उदाहरणं? पतत्रिः पक्षी। तर्हि पत अत्रिन्, अत्रिनः अत्रि इति अवशिष्यते, पत अत्रि पतत्रिः पक्षी इति अर्थः भवति। सम्यक्। कथयति नित्वात् आद्युदात्तः पतत्रि कोशं कथयति पतत्रि पत्रि पत गप तत्पत्र रथाण्डजाः इत्यमरः इति पक्षिणः अन्यानि अपि रूपाणि अत्र उक्तानि वर्तन्ते। शब्दाः पर्यायशब्दाः। सम्यक्। अग्रे सूत्रं भवति मृकणिभ्यामीचिः इति। मृकणिभ्यामिति पञ्चमी द्विवचनान्तम्, ईचिः इति प्रथमान्तं। सूत्रार्थः व्याख्यात्र उच्यते मृङ् प्राणत्यागे कणशब्दार्थः आभ्याम् ईचि प्रत्ययः स्यादित्यर्थः। मृ इत्यस्मात् ईचौ मृ ईचि धातोः गुणः मर ईचि मरीचि। तत्र विभक्तिकार्ये मरीचिः इति किरणः अथवा ऋषिविशेषः भवति, तस्य नाम इदं भवति। कणधातोः ईचि कणीचिः पल्लवः निनादश्च इत्युक्तं मूले कणीचिः। अग्रे सूत्रं भवति श्वयते श्वयतेश्चित् इति। मृकणिभ्यामीचिः इत्यतः ईचिः इत्यनुवर्तते। श्वयते इति पञ्चम्यन्तं, चिदिति प्रथमान्तं। व्याख्याता कथयति टु ओष्वि गतिवृद्ध्योः अस्मात् ईचि प्रत्ययः स्यात्, स च चिदित्यर्थः। चित्वात् चित्वम् अन्तोदात्तत्वार्थम् इत्युक्तम्।
किमुदाहृतं श्वयीचिः तर्हि श्वी ईचि धातोः गुणः अयादेशः श्वे ईचि अयादेशः श्वय ईचि श्वय ईचि श्वयीचि कोऽर्थः व्याधिः श्वयीचिः व्याधिः इत्यर्थो भवति सम्यक् ततः अग्रिमं सूत्रं भवति वेयोडिच्चा इति वेयः इति पञ्चम्यन्तं भवति डित् इति प्रथमान्तं च इति च अव्ययपदं भवति प्रकृते अपि मृगणीभ्याम् ईचिः इत्यतः ईचिः इत्यनुवर्तते सूत्रार्थः व्याख्यात्र उच्यते वेयतन्तुसन्ताने अस्मादीचिः डित् स्यात् नाम ईचि प्रत्ययः भवति यः स डित्वेन अतिदिश्यते नाम तस्मिन् डित्वम् अतिदिश्यते तर्हि वे ईचि डित्वात् ए इत्येतस्य लोपः तदेव कथयति डित्वाटि लोपः कथयति अन्यथा अयादेशे श्वचीवत् वयचीरिति स्यात् अनिष्टं रूपमिति भावः अपेक्षितं तु वीचिः इति कोऽर्थः तरङ्गः वीचिस्तरङ्गः नै समासे अवीचिर्नरकभेदः इति कथयति अस्तु अग्रे सूत्रमुच्यमानमस्ति मूले व्याख्यायाञ्च ऋहनिभ्यामूषन् इति तत्र ऋगतौ हनहिंसागत्योः आभ्याम् ऊषन् स्यात् ऊषन् इति प्रत्ययः इत्यर्थः तर्हि उदाह्रियते अरूष इति मूले अरूषः कोऽर्थः सूर्यः कथयति ऊषनिगुणः व्याख्याता कथयति नाम ऋ इत्येतस्य अ इति रपरस्सन् गुणः प्रवर्तते इति भावः ततः हन धातोः ऊषनि हनूष राक्षसः एवं खलु राक्षसार्थेदमुच्यते हनूषं हनूमान् हन्ति इति अपि प्रासः भवितुमर्हति अस्तु अग्रे सूत्रं भवति पुरः कुशन् इति पुरः इति पञ्चम्यन्तं कुशन् इति प्रथमान्तं व्याख्यातसूत्रार्थं कथयति पुर अग्रगमने अस्मात् कुशन् स्यात् एवं खलु पुरुषः पुर ऊष पुर उष पुर कुशन् कुशनः उष इति अवशिष्यते पुर उष पुरुष एवं खलु अतः तत्र कुशनः कित्वात् लघुपदगुणः न भवति पुरुषः इति सिद्ध्यति कथयति कुशनः कित्वात् गुणाभावः ननु कथं तर्हि पूरुष इत्यत्राह अन्येषामपि इति मूले पश्यन्तु अन्येषामपि इति दीर्घः पूरुषः इति पूरुष इत्यपि भवति इति सिद्ध्यति एवं खलु तद् अष्टाध्यायीस्थम् इदं सूत्रम् अन्येषामपि दृश्यते सम्यक् ततः अग्रिमं भवति सूत्रं प्रूनहि कलिभ्य उषच् इति प्रूनहि कलिभ्य इति पञ्चम्यन्तं भवति उषच् इति प्रथमान्तं भवति तत्र सूत्रार्थः उच्यते व्याख्यात्र ऋपालनपूर्णयोः नः बन्धने कलशब्दसङ्ख्यानयोः एभ्यः उषच् स्यात् उषच् इति प्रत्ययो भवति इति भावः एवं खलु तर्हि पृधातोः उषचि गुणः भवति परुषम् इति साध्यते न वा कोऽर्थः कठोरं नः धातोः उषचि नहुषः कश्चन राजा अथवा नागविशेषस्यापि नाम भवति कलधातोः
उषचि कलुषं नाम पापम् अथवा दुष्कृत्यम् इति इमानि अत्र उदाहरणानि भवन्ति। अग्रिमं सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरिवन्तोष्टूयमानोऽप्यगुणो विभृजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र उणादिप्रकरणस्य चतुर्थस्य अस्य पादस्य तृतीय एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।